ॐ करालवदनां घोरं मुक्तकेशिं चतुर्भुजं कालिकां दक्षिणां दिव्यं मुण्डमाला विभूषितं सद्दोच्छिन्नशीतस्तर्कवामार्धकरं अभयं वरदं चैव दक्षिणार्धोकपाणिकं महामेघप्रोवं श्यामं तदाश्चैव दिगम्बरीं घण्टावसक्तमण्डाली जलद्वीपचर्चितं करुणावतं सतानीलसमजिमभयानकम् ऊर्ध्वं शङ्करालसङ्कीर्णनतपयोधरं समानन्तरसङ्घातैक्रीतपाण्ड्यसन्मुखिं सिद्धद्वैतवत्रदाराविस्फुरीतारणं घोरां महारुद्रिं ससानलयवासिनीं बालार्कमण्डलोकारलोचननितयन्नीतं शबरूपमहादेव हृदयवृद्धसङ्गीतं श्रीवावी घोरणावावी चतुर्दिक्समन्वितं महाकालिनौ सत्समन्वीपरीतासुरं सूर्यप्रसन्नवनां एवं सञ्चिन्त्य कालीं धर्मकामार्थसिद्धिदं नमो नमः शिवाय सन्ताय कारणत्रय हेतवे वेदान्तत्मानन्दं परमेश्वर। ॐ सर्वमङ्गलमङ्गल्ये श्री ॐ करालवदनां घोरं मुक्तकेशिं चतुर्भुजं कालिकां दक्षिणां दिव्यं मुण्डमाला विभूषितं सद्दोच्छिन्नशीतस्तर्कवामार्धकरं भुजम् अभयं वरदं चैव दक्षिणार्धोकपाणिकं महामेघप्रोवं श्यामं तदाश्चैव दिगम्बरीं घण्टावसक्तमण्डाली जलद्वीपचर्चितं करुणावतं सतानीलसमजिमभयानकम् ऊर्ध्वं शङ्करालसङ्कीर्णनतपयोधरं समानन्तरसङ्घातैक्रीतपाण्ड्यसन्मुखिं सिद्धद्वैतवत्रदाराविस्फुरीतारणं घोरां महारुद्रिं ससानलयवासिनीं बालार्कमण्डलोकारलोचननितयन्नीतं शबरूपमहादेव हृदयवृद्धसङ्गीतं श्रीवावी घोरणावावी चतुर्दिक्समन्वितं महाकालिनौ सत्समन्वीपरीतासुरं सूर्यप्रसन्नवनां एवं सञ्चिन्त्य कालीं धर्मकामार्थसिद्धिदं नमो नमः शिवाय सन्ताय कारणत्रय हेतवे वेदान्तत्मानन्दं परमेश्वर। ॐ सर्वमङ्गलमङ्गल्ये श्री ॐ करालवदनां घोरं मुक्तकेशिं चतुर्भुजं कालिकां दक्षिणां दिव्यं मुण्डमाला विभूषितं सद्दोच्छिन्नशीतस्तर्कवामार्धकरं भुजम् अभयं वरदं चैव दक्षिणार्धोकपाणिकं महामेघप्रोवं श्यामं तदाश्चैव दिगम्बरीं घण्टावसक्तमण्डाली जलद्वीपचर्चितं करुणावतं सतानीलसमजिमभयानकम् ऊर्ध्वं शङ्करालसङ्कीर्णनतपयोधरं समानन्तरसङ्घातैक्रीतपाण्ड्यसन्मुखिं सिद्धद्वैतवत्रदाराविस्फुरीतारणं घोरां महारुद्रिं ससानलयवासिनीं बालार्कमण्डलोकारलोचननितयन्नीतं शबरूपमहादेव हृदयवृद्धसङ्गीतं श्रीवावी घोरणावावी चतुर्दिक्समन्वितं महाकालिनौ सत्समन्वीपरीतासुरं सूर्यप्रसन्नवनां एवं सञ्चिन्त्य कालीं धर्मकामार्थसिद्धिदं नमो नमः शिवाय सन्ताय कारणत्रय हेतवे वेदान्तत्मानन्दं परमेश्वर। ॐ सर्वमङ्गलमङ्गल्ये श्री ওটা টগর কালা সব ঝরে পড়ে যাবে। কোনটায়? করবে।